आचमनीयं समर्पयामि सर्वकालक्षहीनाय परिपूर्णसुखात्मने मधुपर्कं महादेव कल्पयामि प्रसीद मे श्रीसाम्बाय नमः मधुपर्केन स्नापयामि हरये ओं नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च परल्वाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च कृसर्याय च नमो याम्याय च क्षेम्याय च नमो ऊर्ध्याय च कल्याय च नमो श्लोक्याय च वस्पन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुसेनाय च शिरताय च नमः सूराय च वृन्दते च नमो वर्मणे च वरदने च नमो बिलवने च कवचने च नमः स्मृताय च सेनाय च हरये ओं अग्निशमाइन्द्रस्वमे सोमशमाइन्द्रस्वमे सविताजमाइन्द्रस्वमे सरस्वतीजमाइन्द्रस्वमे ओषाजमाइन्द्रस्वमे बृहस्पतिशमाइन्द्रस्वमे मित्रशमाइन्द्रस्वमे वर्णशमा इन्द्रस्वमे तुष्टाजमाइन्द्रस्वमे धाताजमाइन्द्रस्वमे विष्णुशमाइन्द्रस्वमे अश्विनौजमाइन्द्रस्वमे मरुतशमाइन्द्रस्वमे विश्वेशमादेवाइन्द्रस्वमे पृथिवीकमाइन्द्रस्वमे